श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् एकोनसप्ततितमः सर्गः। कृत्वैवमुदकं तस्मै प्रस्थितौ राघवौ तदा अवेक्षन्तौ वने सीतां जग्मतुः पश्चिमां दिशं तां दिशं दक्षिणां गत्वा शरचापासिधारिणौ अविप्रहरतमैक्ष्वाकौ पन्थानं प्रतिपेदतुः। गुल्मैर्वृक्षैश्च बहुभिर्लताभिश्च प्रवेष्टितम् आवृतं सर्वतो दुर्गं गहनं घोरदर्शनं व्यतिक्रम्य तु वेगेन गृहीत्वा दक्षिणां दिशं सुभीमं तन्महारण्यं व्यतियातौ महाबलौ। ततः परं जनस्थानास्त्रिकोशं क्रोशं गम्य राघवौ क्रोञ्चारण्यं विविशतुर्गर्हनं तौ महौजसौ। नानामेघधनप्रज्ञं प्रहृष्टमिव सर्वतः नानावर्णैः शुभैः पुष्पैः मृगपक्षिगणैर्युतं दृक्षमाणौ वैदेहीं तद्वनं तौ विचिन्वतुः। तत्र तत्रावतिष्ठन्तौ सीताहरणदुःखितौ ततः पूर्वेण तौ गत्वा त्रिक्रोशं भ्रातरौ तदा क्रौञ्चारण्यमतिक्रम्य मतङ्गाश्रममन्तरे दृष्ट्वा तु तद्वनं घोरम् बहुभीमस्मृगाद्विजं नानावृक्षसमाकीर्णं सर्वं गहनपादपं ददृशा ते गिरौ तत्र दरीं दशरथात्मजौ पातालसमगम्भीरां तमसा नित्यसंवृताम् आसाद्यच्च नरव्याघ्रौ दर्यास्तस्या विदूरतः ददर्श तु महारूपां राक्षसीं विकृताननां भयतामल्पसत्त्वानां भीभस्तां रौद्रदर्शनां लम्बोदरीं तीक्ष्णदंष्ट्रां करालीं परुषत्वचं भक्षयन्ती मृगान् भीमान् विकटां मुक्तमूर्धजाम् अवैक्षतां तु तौ तत्र भ्रातरौ रामलक्ष्मणौ सासमासाद्य तौ वीरौ व्रजन्तं भ्रातुरग्रतः येहि रंस्यावहेत्युक्त्वा समालम्भत लक्ष्मणम् उवाच चैनं वचनं सौमित्रीम् उपगुह्य च अहं त्वयोमुखी नाम लाभस्ते त्वमसि प्रियः नाथ पर्वतदुर्गेषु नदीनां पालिनेषु च आयुश्चिरमिदं वीर त्वं मया सह रंस्यसे। एवमुक्तस्तु कुपितः खड्गम् मुद्धृत्य लक्ष्मणः कर्णनासास्तनं तस्य निचकर्तारिसूदनः। कर्णनासे निकृत्ते तु विस्वरं विननादसा यथागतं प्रदुद्राव राक्षसी घोरदर्शना तस्यां गतायां गहनं व्रजन्तौ वनमौजसाम् आसेदतुरमिग्न मित्रघ्नौ भ्रातरौ रामलक्ष्मणौ। लक्ष्मणस्तु महातेज सत्त्ववाञ्छीलवाञ्छुचिः अब्रवीत् प्राञ्जलिर्वाक्यं भ्रातरं दीप्ततेजसं स्पन्दते मे दृढं बाहुर् उद्विग्नमिव मे मनः प्रायशश्चाप्यनिष्ठानि तिमितान्युपलक्ष्ये तस्मा सज्जी भवार्य त्वं कुरुष्व वचनं मम ममैव हि निमित्तानि सद्यः शंसन्ति सम्भ्रमम्। एष वञ्चुलको नाम पक्षी परमदारुणः आवयोर्विजयं युद्धे शंसन्निव विनर्दति
तयोरन्वे परतोरेवं सर्वं तद्वनं मोजसा संजज्ञे विपुलशब्दः प्रभञ्जन्निव तद्वनं संवेष्टितमिवात्यर्थं गहनं मातरिष्वना वनस्य तस्य शब्दोऽभूत् वनमात्पूरयन्निव तं शब्दं काङ्क्षमानस्तु रामः खड्गी महानुज सहानुजः ददर्श सुमहाकायं राक्षसं विपुलो रसम् आसेदतुश्च तद्रक्षस्तावुभौ प्रमुखे स्थितं विवृद्धमशिरो ग्रीवं कबन्धमुदरे मुखं रोमभिर्निशितैस्तीक्ष्णैर्महागिरिमिवोच्छितम् इवोच्छ्रितं नीलमेघनिभं रौद्रं मेघस्तनितनिःस्वनम् अग्निज्वालनिकाशेन ललाटस्थेन दीप्यता महापक्ष मेन पिंगेन विपुलेनायतेन च एकेनो रसि घोरेण नयनेन सुदर्शिना महादंष्ट्रोपपन्नं तं लेलिहानं महामुखं भक्षयत्रं महाघोरान् ऋक्षसिंहमृगाद्विजान् घोरौ भुजौ विकुर्वाणा मुभौ योजनमायतौ कराभ्यां विविधान् गृह्य ऋक्षान् पक्षिगणान् मृगान् आकर्षन्तं विकर्षन्तम् अनेकान् मृगयूतपान् स्थितमावृत्य पन्तानं तयोर्भ्रात्रोः प्रपन्नयोः अत तं समतिक्रम्य क्रोशमात्रं ददर्शतुः महान्तं दारुणं भीमं कबन्धं भुजसंवृतं कबन्धमिव संस्थानादधि घोरप्रदर्शनं स महाबाहुरत्यर्थं प्रसार्य विपुलौ भुजौ जग्राहसहितावेश राघवौ पीडयन् बलात् खड्गिनौ दृढदन्वानौ तिग्मतेजौ महाभुजौ भ्रातरौ विवशं प्राप्तौ कृष्यमाणौ महाबलौ तत्र धैर्याच्च शूरस्तु राघवो नैव विव्यते बाल्यादन्नाश्रयच्चैव लक्ष्मणस्त्वभिविव्यते उवाच च विषण्णः सन् राघवम् राघवानुजः पश्य मां विवशं वीर राक्षसस्य वशङ्गतं मयैकेन तु विनियुक्तः परिमुच्यत्क राघव मां हि भूतबलिं दत्त्वा पलाय स्वयथा सुखम् अधिगन्तासि वैदेहीम् अचिरेणेति मे मतिः प्रतिलभ्य च काकुत्स्थ पितृपैतामही महीम् तत्र मां रामराज्यस्थ स्मर्तुमर्हसि सर्वदा लक्ष्मणेनैव मुक्तस्तु रामसौमित्रिमब्रवीत् मा स्मरत्रासंवृता वीर नहि त्वाद्दग्धि दग्विषीदति एतस्मिन्नन्तरे क्रूरो भ्रातरौ रामलक्ष्मणौ तावुवाच महाबाहुः कबन्धो दानवोत्तमः कौयुवां वृषभस्कन्धौ महाखड्ग धनुर्धरौ घोरं देशमिमं प्राप्तौ दैवेन मम चाक्षुषौ वदतं कार्यमिह त्वां किमर्थं चागतौ युवां इमं देशमनुप्राप्तौ क्षुतार्थस्येह तिष्ठतः सबान चापगड्गौ च तीक्ष्णशृङ्गा विवर्षभौ मां तूर्णमनुसम्प्राप्तौ दुर्लभं जीवितं हि वां तस्य तद्वचनं श्रुत्वा कबन्धस्य दुरात्मनः
उवाच लक्ष्मणं रामो सुखे मुखेन परिशुष्यतां कृच्छ्रात् कृच्छ्रतरं प्राप्य दारुणं सत्यविक्रमं व्यसनं जीवितान्ताय प्राप्तमप्राप्य तां प्रियां कालस्य सुमहत् वीर्यं सर्वे भूतेषु लक्ष्मण सर्वभूतेषु लक्ष्मण त्वां च मां च नरव्याघ्र व्यसनैः पश्य मोहितौ नहि भारोऽस्ति ते दैवस्य सर्वभूतेषु लक्ष्मण शूराश्च बलवन्तश्च कृतास्राश्च रणाजिरे कालाभिपन्ना सीदन्ति यथा बालुक सेतवः इति ब्रुवाणो दृढसत्यविक्रमो महायशा दाशरथिः प्रतापवान् अवेक्ष्य सौमित्रिमुदग्रविक्रमः स्थिरां तदा स्वां मतिमात्मनाकरोत् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे एकोनसप्ततितमः सर्गः।